सुमन्त्रवाक्यम् तस्य त्वेवं प्रभावस्य धर्मज्ञस्य महात्मनः सुतार्धं तप्यमानस्य नासीद्वंशकरः सुतः चिन्तयानस्य तस्येयं बुद्धिरासीन्महात्मनः सुतार्धी वाजिमेदेन किमर्थं न यजाम्यहम् स निश्चितां मतिं कृत्वा यष्टव्यमिति बुद्धिमान् मन्त्रिभिः सह धर्मात्मा सर्वैरेव कृतात्मभिः ततो ब्रवीदिदं तेजाः सुमन्त्रं मन्त्रिसत्तमं शीघ्रमानय मे सर्वान्गुरूंस्तान् स पुरोहितान् ततः सुमन्त्रस्त्वरितं गत्वा त्वरितविक्रमः समानयत्स तान् सर्वान्गुरूंस्तान् वेदपारगान् सुयज्ञं वामदेवं च जाबालिमद काश्यपं पुरोहितं वसिष्ठं च ये चान्ये द्विजसत्तमाः तान् पूजयित्वा धर्मात्मा राजा दशरथस्तदा इदं धर्मार्थसहितं श्लक्ष्णं वचनमब्रवीत् मम लालप्यमानस्य पुत्रार्थं नास्ति वै सुखं तदर्थं हयमेदेन यक्ष्यामीति मतिर्मम तदहं यष्टुमिच्छमि शास्त्रदृष्टेन कर्मणा कथं प्राप्स्याम्यहं कामं बुद्धिरत्र विचार्यताम् ततः साध्विति तद्वाक्यं ब्राह्मणाः प्रत्यपूजयन् वसिष्ठप्रमुखाः सर्वे पार्थिवस्य मुखेरितम् ऊचुश्च परमप्रीताः सर्वे दशरथं वचः संवाराः संव्रियन्तां ते तुरगश्च विमुच्यताम् सरैवाश्चोत्तरे तीरे यज्ञभूमिर्विधीयताम् सर्वदा प्राप्स्यसे पुत्रानभिप्रेतांश्च पार्थिव यस्य ते धर्मिकी बुद्धिरियं पुत्रार्थमागता ततः प्रीतोऽभवद्राजा श्रुत्वैतद्विजभाषितम् अमात्यांश्चाब्रवीद्राजा हर्षपर्याकुलेक्षणः संवाराः संव्रियन्तां मे गुरूणां वचनादिः समर्थाधिष्ठितश्चास्वः सोपाध्यायो विमुच्यताम् सरैवाश्चोत्तरे तीरे यज्ञभूमिर्विधीयताम् पदिहेनु शान्तयश्चाभिवर्धन्तां यदाकल्पं यथाविधि शक्यः कर्तुमयं यज्ञः सर्वेणापि महीक्षिता नापराधो भवेत्कष्टो यद्यस्मिन् क्रतुसत्तमे छिद्रं हि मृगयन्तेऽत्र विद्वांसो ब्रह्मराक्षसाः विधिहीनस्य यज्ञस्य सद्यः कर्ता विनश्यति तद्यदा विधिपूर्वं मे क्रतुरेष समाप्यते तदा विधानं क्रियतां समर्थाः करणेष्विह तदेति चाब्रुवन् सर्वे मन्त्रिणः प्रत्यपूजयन् पार्थिवेन्द्रस्य तद्वाक्यं यदा ज्ञप्तं निशम्यते तदा द्विजास्ते धर्मज्ञा वर्धयन्तो नृपोत्तमम् अनुज्ञातास्ततः सर्वे पुनर्जग्मुर्यथागतं विसर्जयित्वा तान् विप्रान् सचिवानिदमब्रवीत् ऋत्विग्भिरुपसन्दिष्टो यथावत्क्रतुराप्यताम् इत्युक्त्वा नृपशार्दूलः सचिवान् समुपस्थितान् विसर्जयित्वा स्वं वेश्म प्रविवेश महाद्युतिः ततः स गत्वा ताः पत्नीर्नरेन्द्रो हृदयप्रियः उवाच दीक्षां विशतयक्ष्येऽहं सुतकारणात् तासां तेनातिकान्तेन वचनेन सुवर्चसां मुखपद्मान्यशोभन्त पद्मानीव हिमात्यये इत्यार्षे श्रीमद्रामायणे वाल्मीकिये आदिकाव्ये बालकाण्डे 8मः सर्गः।